एकपञ्चाशं संभाषणम् कार्यकर्तृगृहम् अद्य शीघ्रम् आगच्छतु विजयनगरं गच्छावः विजयनगरे कः विशेषः अद्य एव खलु संध्यायाः विवाह अतः शीघ्रं गच्छावः अद्य कार्यालये बहु कार्याणि सन्ति केशव कृपायां मंथन कार्यक्रम अतः विवाह गमनम् न भवेत् भवतः सर्वदा कार्यालये कार्याणि भवन्ति रविवासरे अपि विरामः नास्ति कुत्रापि गमनम् एव न भवति मालती खेदः मास्तु कार्यालये दशवादने सीमायाः पाठः अस्ति अतिथिगृहे दीपव्यवस्था सभांगणे कार्यक्रमस्य व्यवस्था कपाटिकायां पुस्तकानां योजनं ग्रंथालये आसन्दानां व्यवस्थापनं पत्रिकायाः नीतामुद्रणालये दानं तन्मध्ये राजाजीनगरे कार्यकर्तृगोष्ठी निर्वहणं इत्यादीनि कार्याणि सन्ति अत्र किं कार्यं परित्यजामि अन्ये कार्यकर्तारः न सन्ति वा सुरेशः लखनौ गतवान् नारायणः कोलकाता नगरं गतवान् ते त्रयः शिबिरं गच्छन्ति पुनः के सन्ति किमपि करोतु